మాట్లాడితే అయ్యగారు పక్కన జరగండి అంటారు. అయ్యగారు పక్కన జరగాలంటే అయ్యగారి చేతులు ఏదో ఒకటి పెట్టాలి. పైన చూసుకోండి పైన చేతులు కంగారు కంగారు
ఓం నమః సదసే నమః సదసస్పతయే నమః సకీనాం పురోగాణాం చక్షుషే నమో దివే నమః పృథివ్యై సప్రదసవాం మే గోపాయ ते च सभ्या सभासदः तानिन्द्रियावतत्कुरु सर्वमायुरुपासदाम् अहे बुद्धियमन्त्रं मे गोपाय यमृषयस्त्रैर्वेदा विदुः विजस्सामान्यजोगुंषि साहि श्रीरमुता सदाम् नमो महभ्यो नमो बकेभ्यो नमो युवभ्यो नम आसिनेभ्यः यजामदेवान्यदि शक्नवा ममाध्याय शिष्यं समावृक्षिदेवाः अयं मुहूर्तस्तु मुहूर्तोऽस्तु तदेव लग्नं सुदं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेङ्गृगं स्मरामि श्रीलक्ष्मीनारायणाभ्यां नमः श्रीसीतारामाभ्यां नमः श्रीकेशवादिचित्रविंशतिमूर्तिदेवताभ्यो नमः श्रीपराङ्कुशपरकालादित्वस्वाचार्यादि सर्वेभ्यो श्रीमहाभागवतेभ्यो नमः इति सभा नमस्कारं कुर्यात् ओं ब्रह्मादीनां गुरुं पूर्वम् इन्दिरा गृहमेदिनं पाञ्चरात्रप्रवक्तारं वन्दे नारायणं प्रभुं विश्वक्सेनं ददाताक्षं भरद्वाजं कपिञ्जनं वसिष्ठां मुनिं वन्दे पाञ्चरात्रप्रवक्तकान् प्राणानायम्या सङ्कल्प्याम् ओम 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 मेरा श्री गुरुमदेवता सुतं चंदासने विनिवंदनाय नमः प्रणोस्या परब्रह्म ऋषि परमात्मा देवता देवी गायत्री चंदा प्राणायामे विनियोगः ओम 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 भगवदनुज्ञा भवत्कैंकर्य रूपं सुरेशोनु तदब्दुव्यां जम्बुद्वीपे परदोषपर्दखण्डे मेरो दक्षिण दिग्भागे श्रीरंगस्य उत्तर दिक्प्रदेशे गंगा कावेर्योर्मध्यदेशे दण्डकारण्ये श्रीरामक्षेत्रे अस्मिन् देवालय समीपे अस्मिन् श्री कृष्णालये अस्मिन् वर्तमाने व्यवहारिक चान्द्रमानेन श्री प्रभवादि षष्टि संवत्सराणां मध्ये श्री क्रोधिनाम संवत्सरे उत्तरायणे हेमन्त ऋतु पौष्यमासे कृष्णपक्षे तृतीयायां दिदोवासरः वासरस्तु शुभवासरे गुरुवासरे शुभनक्षत्रे आश्लेषा नक्षत्रे शुभयोग शुभकरणे एवं गुणविशेषण विशिष्टायामस्यां शुभतिदोऽन्तानेक दिव्यावतारस्य देवदेवोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य श्रीवसुग्रयोग्यताबलसिद्ध्यर्थं श्रीवैकुण्ठ एकादशी प्रयुक्ता अध्ययनोत्सवाच्चे कर्मणे सप्त वडवर्ति नागराजु कुमला नामदेश्य सकुटुम्बस्य कमर्शियल गोत्रोद्वस्य राजेंद्र कुमार शैलजा नामदेश्य सकुटुम्बस्य उत्तमल गोत्रोद्वस्य धनंजय गोत्रोद्वस्य सकुटुम्बस्य शांडिल्य ऋषि गोत्रो